आज हेउछि नृसिंह जन्म श्री नरसिंहଙ୍କର जन्म दिवस। ଏହି ଅବସରରେ ଆସନ୍ତୁ ଶୁଣିବା ଶ୍ରୀ ନରସିଂହ କବଚମ୍। ଏହି କବଚ ଶ୍ରବଣ ଏବଂ ପାଠ କରିବା ଦ୍ୱାରା ଗ୍ରହମାନଙ୍କର କୁପ୍ରଭାବ କମ୍ ହୋଇଥାଏ। ଏହି କବଚ ସବୁ ପ୍ରକାର ବିପଦରୁ ରକ୍ଷା କରିଥାଏ। ଭୂତ ପ୍ରେତ ପିଶାଚ ଓ କଳା ଯାଦୁର ପ୍ରଭାବ ନଷ୍ଟ କରିଦିଏ। ଏହାଦ୍ୱାରା ସବୁ ପ୍ରକାର ସୁଖ ସମୃଦ୍ଧି ପ୍ରାପ୍ତ ହୁଏ ଏବଂ ପ୍ରତିଷ୍ଠା ବଢ଼େ। ଶ୍ରୀ ନରସିଂହ କବଚମ୍। ନୃସିଂହ କବଚଂ ବକ୍ଷ୍ୟେ ପ୍ରହ୍ଲାଦେନୋଦିतं ପୁରା ସର୍ବରକ୍ଷାକରଂ ପୁଣ୍ୟଂ ସର୍ବୋପଦ୍ରବନାଶନଂ ସର୍ବସମ୍ପତ୍କରଂ ଚୈବ ସ୍ୱର୍ଗମୋକ୍ଷପ୍ରଦାୟକଂ ଧ୍ୟାତ ନୃସିଂହଂ ଦେବେଶଂ हेमसिंहासनस्थितं बिभ्रतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितरस्कं रत्नकेयूरमुद्रितं तप्त काञ्चन संकाशं पीत निर्मलवासनम् इन्द्रादिसुरमौळिस्थ स्फुरन्माणिक्यदीप्तिभिः विराजित पदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितं सुहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तम्भवासः फालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरि मुर्निर्भयस्तुतिप्रियः नासां मे सिंहनाशस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहरसनं मम वक्त्रं पातिदुवदनः सदा प्रह्लादवन्दितः नृसिंह पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुज नृसिंह पातु मे भुजौ करौ मे देववरद नृसिंह पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक् उरुमनोभवः पातु जानुनी नररूपदृक् जङ्घे पातु धराभार हर्ता यशो नृकेसरी शूरराज्यप्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षपुरुषः पातु मे सर्वशस्तनुं मोहग्रपूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंह पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मूर्त्युर्मूर्त्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठे नित्यं सर्वपापैः प्रमुच्यते पुत्रबान्धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं
तं तं प्राप्नोत्य संशयं सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्ष दिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरगसम्भूत विशापहरणं परम् ब्रह्मराक्षसयख्यानां दुरोत्सारणकारणं भुर्जे वातालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत्। एकसन्ध्यं त्रिसन्ध्यं वा य पठे नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति। द्वात्रिंशतिसहस्राणि पठेत् शुद्धात्मनां नृणां कवचस्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते। अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत्। त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगाः प्रणश्यन्ति ये च स्युकुक्षिसम्भवाः। किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत् मनसा चिन्तितं यत् स तच्चाप्नोति संशयम्। गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रोप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संघरतं भरन्तं वीक्ष्यन्तं घूर्णयन्तं शरनिकरसर्तै दिव्यसिंहं नमामि दिव्यसिंहं नमामि दिव्यसिंहं नमामि। इति श्री ब्रह्माण्डपुराणे प्रह्लादोक्तं श्री नृसिंहकवचम्। नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं बिभ्रतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्रादिसुरमौळिस्थ स्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितं सुहृत्कमलसंवासं कृत्वा तु कवचं पठेत्। नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तम्भवासः हालं मे रक्षतु ध्वनिं। नृसिंहो मे दृशौ पातु सोमो सूर्याग्निलोचनः स्मृतिं मे पातु नृहरि मुर्निर्भयस्तुतिप्रियः नासां मे सिंहनाशस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहरसनं मम वक्त्रं पाति दुवदनः सदा प्रह्लादवन्दितः नृसिंह पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुज नृसिंह पातु मे भुजौ
करौ मे देव वरद नृसिंह पातु सर्वतः हृदयं योगी साध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याख्य वक्षः कुक्षि विदारणः नाभिं मे पातु नृहरिः स्वनाभिब्रह्म संस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक् उरु मनोभवः पातु जानुनि नररूपदृक् जङ्घे पातु धराभार हर्ता यशो नृकेसरी शूरराज्यप्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षपुरुषः पातु मे सर्वशस्तनुं मोहग्रपूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंह पातु वायव्यां सौम्यां भूषणविग्रह ईशान्यां पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मूर्त्युर्मूर्त्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठे नित्यं सर्वपापैः प्रमुच्यते पुत्रबान्धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोति संशयं सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरगसम्भूत विशापहरणं परं ब्रह्मराक्षसयख्यानां दुरोत्सारणकारणं भुर्जे वातालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा य पठे नियतो नरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति 32 पठेत् क्षुधात्मनं नृणां कवचस्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगाः प्रणश्यन्ति ये च स्युकुक्षिसम्भवः किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत् मनसा चिन्तितं यत् स तच्चाप्नोति संशयम् गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रोप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संघरतं भरन्तं वीक्ष्यन्तं घूर्णयन्तं शरनिकरसर्तै दिव्यसिंहं नमामि दिव्यसिंहं नमामि दिव्यसिंहं नमामि इति श्री ब्रह्माण्डपुराणे प्रह्लादोक्तं श्री नृसिंहकवचं नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं
ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं बिभ्रतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्रादिसुरमौळिस्थ स्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितं सुहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तम्भवासः हालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरि मुर्निर्भयस्तुतिप्रियः नासां मे सिंहनाशस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहरसनं मम वक्त्रं पातिदुवदनः सदा प्रह्लादवन्दितः नृसिंह पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुज नृसिंह पातु मे भुजौ करौ मे देववरद नृसिंह पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याख्य वक्षः कुक्षिविदारणः नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक् उरुमनोभवः पातु जानुनी नररूपदृक् जङ्घे पातु धराभार हर्ता यशो नृकेसरी शूरराज्यप्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षपुरुषः पातु मे सर्वशस्तनुं मोहग्रपूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंह पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यं पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मूर्त्युर्मूर्त्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठे नित्यं सर्वपापैः प्रमुच्यते पुत्रबान्धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोति संशयं सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरगसम्भूत विशापहरणं परम् ब्रह्मराक्षसयख्यानां दुरोत्सारणकारणं भुर्जे वातालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा य पठे नियतो नरः सर्वमङ्गलमाङ्गल्यं
भुक्तिं मुक्तिं च विन्दति। 32 पठेत् क्षुधात्मनं नृणां कवचस्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते। अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत्। त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत्। तस्य रोगाः प्रणश्यन्ति ये च स्युकुक्षिसम्भवाः। किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत्। मनसा चिन्तितं यत् स तच्चाप्नोति संशयम्। गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रोप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संघरतं भरन्तं वीक्ष्यन्तं घूर्णयन्तं शरनिकरसर्तै दिव्यसिंहं नमामि। दिव्यसिंहं नमामि। दिव्यसिंहं नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा। सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकम्। ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं बिभ्रतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनं इन्द्रादिसुरमौळिस्थ स्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितं सुहृत्कमलसंवासं कृत्वा तु कवचं पठेत्। नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तम्भवासः हालं मे रक्षतु ध्वनिं। नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरि मुर्निर्भयस्तुतिप्रियः। नासां मे सिंहनाशस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहरसनं मम। वक्त्रं पातिदुवदनः सदा प्रह्लादवन्दितः नृसिंह पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुजौ नृसिंह पातु मे भुजौ। करौ मे देववरदौ नृसिंह पातु सर्वतः। हृदयं योगिसाध्यश्च निवासं पातु मे हरिः। मध्यं पातु हिरण्याख्य वक्षः कुक्षिविदारणः। नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः। ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं। गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपधृक्। उरुमनोभवः पातु जानुने नररूपधृक्। जङ्घे पातु धराभार हर्ता यशो नृकेसरी। शूरराज्यप्रदः पातु पादौ मे नृहरीश्वरः। सहस्रशीर्षपुरुषः पातु मे सर्वसस्तनुं।
मोहग्रपूर्वतः पातु महावीराग्रजोऽग्नितः। महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ। पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः। नृसिंह पातु वायव्यां सौम्यां भूषणविग्रहः। ईशान्यं पातु भद्रो मे सर्वमङ्गलदायकः। संसारभयदः पातु मृत्युर्मृत्युर्नुकेसरी। इदं नृसिंहकवचं प्रह्लादमुखमण्डितं। भक्तिमान्यः पठे नित्यं सर्वपापैः प्रमुच्यते। पुत्रबान्धनवान् लोके दीर्घायुरुपजायते। यं यं कामयते कामं तं तं प्राप्नोति संशयम्। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं। वृश्चिकोरगसम्भूत विशापहरणं परम्। ब्रह्मराक्षसयक्षाणां दुरोत्सारणकारणं। भुर्जे वातालपत्रे वा कवचं लिखितं शुभं। करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः। देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत्। एकसन्ध्यं त्रिसन्ध्यं वा य पठे नियतनरः। सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति। द्वात्रिंशत्सहस्राणि पठेत् शुद्धात्मनां नृणां। कवचस्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते। अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम्। तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत्। त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च। प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत्। तस्य रोगाः प्रणश्यन्ति ये च स्युकुक्षिसम्भवाः। किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत्। मनसा चिन्तितं यत् स तच्चाप्नोति संशयम्। गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं। रोप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं। क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संघरतं भरन्तं। वीक्ष्यन्तं घूर्णयन्तं शरनिकरसर्तै दिव्यसिंहं नमामि। दिव्यसिंहं नमामि। दिव्यसिंहं नमामि। इति श्री ब्रह्माण्डपुराणे प्रह्लादोक्तं श्री नृसिंहकवचं। नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा। सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं। सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं। ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं। बिभ्रतास्यं त्रिनयनं शरदिन्दुसमप्रभं। लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं। चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं। सरोजशोभितरस्कं रत्नकेयूरमुद्रितं। तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम्। इन्द्रादिसुरमौळिस्थ स्फुरन्माणिक्यदीप्तिभिः। विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः। गरुत्मता सविनयं स्तूयमानं मुदान्वितं। सुहृत्कमलसंवासं
कृत्वा तु कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तम्भवासः हालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमो सूर्याग्निलोचनः स्मृतिं मे पातु नृहरि मूर्निर्भयस्तुतिप्रियः नासां मे सिंहनाशस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहरसनं मम वक्त्रं पातिदुवदनः सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुज नृसिंहः पातु मे भुजौ करौ मे देववरद नृसिंहः पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याख्य वक्षः कुक्षिविदारणः नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक् उरुमनोभवः पातु जानुने नररूपदृक् जङ्घे पातु धराभार हर्ता यशो नृकेसरी शूरराज्यप्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षपुरुषः पातु मे सर्वशस्तनुं मोहग्रपूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंहः पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यं पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मूर्त्युर्मूर्त्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठे नित्यं सर्वपापैः प्रमुच्यते पुत्रवान्धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोति संशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणं वृश्चिकोरगसम्भूत विशापहरणं परम् ब्रह्मराक्षसयक्षाणां दुरोत्सारणकारणं भुर्जे वातालपत्रे वा कवचं लिखितं शुभं करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा य पठे नियतनरः सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति द्वात्रिंशतिसहस्राणि पठेत् क्षुधात्मनां नृणां कवचस्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम् तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत् त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत् तस्य रोगाः प्रणश्यन्ति ये च स्युकुक्षिसम्भवाः किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत् मनसा चिन्तितं यत् स तच्चाप्नोति संशयम्
गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रोप्यन्तं तापयन्तं दिवि भुवि दितिजं खेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं सङ्घरतं भरन्तं वीक्ष्यन्तं घूर्णयन्तं शरनिकरसर्तै दिव्यसिंहं नमामि दिव्यसिंहं नमामि दिव्यसिंहं नमामि। इति श्री ब्रह्माण्डपुराणे प्रह्लादोक्तं श्री नृसिंहकवचं। नृसिंहकवचं वक्ष्ये प्रह्लादेनोदितं पुरा। सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनं सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकं ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं बिभ्रतास्यं त्रिनयनं शरदिन्दुसमप्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं सरोजशोभितरस्कं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पीतनिर्मलवासनम् इन्द्रादिसुरमौळिस्थ स्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गरुत्मता सविनयं स्तूयमानं मुदान्वितं सुहृत्कमलसंवासं कृत्वा तु कवचं पठेत् नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भवः सर्वगोपीस्तम्भवासः हालं मे रक्षतु ध्वनिं नृसिंहो मे दृशौ पातु सोमसूर्याग्निलोचनः स्मृतिं मे पातु नृहरि मुर्निर्भयस्तुतिप्रियः नासां मे सिंहनाशस्तु मुखं लक्ष्मीमुखप्रियः सर्वविद्याधिपः पातु नृसिंहरसनं मम वक्त्रं पातिदुवदनः सदा प्रह्लादवन्दितः नृसिंह पातु मे कण्ठं स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोभितभुज नृसिंह पातु मे भुजौ करौ मे देववरद नृसिंह पातु सर्वतः हृदयं योगिसाध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याख्य वक्षः कुक्षिविदारणः नाभिं मे पातु नृहरिः स्वनाभिब्रह्मसंस्तुतः ब्रह्माण्डकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मन्त्राणां गुह्यरूपदृक् उरुमनोभवः पातु जानुनी नररूपदृक् जङ्घे पातु धराभार हर्ता यशो नृकेसरी शूरराज्यप्रदः पातु पादौ मे नृहरीश्वरः सहस्रशीर्षपुरुषः पातु मे सर्वसस्तनुं मोहग्रपूर्वतः पातु महावीराग्रजोऽग्नितः महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतोमुखः नृसिंह पातु वायव्यां सौम्यां भूषणविग्रहः ईशान्यं पातु भद्रो मे सर्वमङ्गलदायकः संसारभयदः पातु मूर्त्युर्मूर्त्युर्नृकेसरी इदं नृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्यः पठे नित्यं सर्वपापैः प्रमुच्यते
पुत्रबान्धवान् लोके दीर्घायुरुपजायते। यं यं कामयते कामं तं तं प्राप्नोति संशयम्। सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणम्। वृश्चिकोरगसम्भूत विशापहरणं परम्। ब्रह्मराक्षसयक्षाणां दुरोत्सारणकारणम्। भुर्जे वातालपत्रे वा कवचं लिखितं शुभम्। करमूले धृतं येन सिद्धेयुः कर्मसिद्धयः। देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत्। एकसन्ध्यं त्रिसन्ध्यं वा यः पठे नियतो नरः। सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति। द्वात्रिंशतिसहस्राणि पठेत् शुद्धात्मनां नृणां। कवचस्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते। अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम्। तिलकं विन्यसेद्यस्तु तस्य ग्रहभयं हरेत्। त्रिवारं जपमानस्तु दत्तं वार्यभिमन्त्र्य च। प्राशयेद्यो नरो मन्त्रं नृसिंहध्यानमाचरेत्। तस्य रोगाः प्रणश्यन्ति ये च स्युकुक्षिसम्भवाः। किमत्र बहुनोक्तेन नृसिंहसदृशो भवेत्। मनसा चिन्तितं यत् स तच्चाप्नोति संशयम्। गर्जन्तं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हठन्तं रूप्यन्तं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं क्षिपन्तं क्रन्दन्तं रोषयन्तं दिशि दिशि सततं संघरतं भरन्तं वीक्ष्यन्तं घूर्णयन्तं शरनिकरसर्तै दिव्यसिंहं नमामि। दिव्यसिंहं नमामि। दिव्यसिंहं नमामि। इति श्रीब्रह्माण्डपुराणे प्रह्लादोक्तं श्रीनृसिंहकवचम्।